भद्रं कर्णेभिः शृणुयाम देवाः। भद्रं पश्येमाक्षिभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेमदेव इदं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्ताक्ष्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव केवलं सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। हृदं भस्मि सत्यं भस्मि। अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधाधारम् अवधाधारम् अवानुजानमवशिष्यम् अवपुरस्तादाद् अवदक्षिणात्ताद् अवभस्तात्ताद् अवजोत्तरात्ताद् अवजोर्ध्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्धाद्। त्वं वाङ्मयस्त्वं चिन्मयः। त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वस्तो जायते। सर्वं जगदिदं त्वस्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यसि। सर्वं जगदिदं त्वयि प्रत्येधि। त्वं भूमिराभो नलो निलो नवः। त्वं चत्वारि वाक्परिमितानि पदानि। त्वं गुणत्रयाधीतः। त्वं कालत्रयाधीतः। त्वं देहत्रयाधीतः। त्वम् अवस्थात्रयाधीतः। त्वं मूलाधारे स्थितोऽसि नित्यम्। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुभरो। गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरसिधं तारेण रुद्धम् एतत्तव मनुस्वरूपम् नकारपूर्वरूपम् अगारो मध्यमरूपम् अनुस्वारस्यान्ध्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गाणेशी विद्या गणकर्षिः निसर्गायत्रे छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्घं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्नविनाशिने शिवसुधाय श्रीवरदमूर्तये नमो नमः। इदमथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापादकोपबाधकात् प्रमुच्यते। प्रादरदीयानो दिवसकृतं पापं नाशयति सायमदीयानो दिवसकृतं पापं नाशयति सायं भ्रातप्रजिञ्झानो भावो भावो भवति सर्वत्रादीयानो अवविघ्नो भवति काममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न ध्येयम् यो यदि मोहाद्धास्यति स पापीयान् भवति। सहस्रावर्तनायं यं काममतीते तं दमनेन साधयेत्। अनेन महागणमतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामनश्नं जपति स विद्यावान् भवति। योऽप्यथर्वणवाक्यम् ब्रह्माध्याचरणं विद्याद्यभिवेदि कदाचनेति यो दूर्वाङ्कुरे रजते स वैश्रवणो भमो भवति। यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति। यः साध्यसमिद्भिर्यजति स सर्वगं स सर्वगं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महापापात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते। स सर्वं लभति स सर्वविद्भवति। य एवं वेद इत्युपनिषत्। सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। सम्बोधकानां परिवारकानां जितेन्द्रियाणां च तपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञः करोति शान्तिं भगवान् गणेशः। Now we heard the famous Ganapati Atharva Shirsha Upanishad chanted by your Dr. Vidyavarathi Subramania Sastrigal, accompanied by Brahmachari Sri Aditya Shivakumar. This mantra considers to be the highest stotra on Mahaganapati, and by chanting this itself, the person will get everything he wants in this material life, as well as he will gain the immortality at the end. I wish all of you should chant or hear this divine mantra every day and get benefited. Om Shri Varchasyamayushyamaroghyamabhitastobhamanam mahiyate dhanyam dhanam vasum bahuputra labham sadasamvatsaram dirghamayuhu.